जलाराम बाबा की। हे रामा पुरुषोत्तम नरहरि नारायण केशव गोविंद गरुड़ध्वज गुणनिधि दामोदर माधव श्री कृष्ण कमलापति यदुपति सीतापति श्रीपति वैकुंठाधिपति चराचरपति लक्ष्मीपति पाहि मां। रामचंद्र भगवान की, उमापति महादेव की, किशन कन्हैया लाल की, सनातन धर्म की, अपने अपने माता पिता गुरु महाराज की। नमः पार्वती पतये हर हर महादेव हर। शास्त्र में लख्યું છે સતેષુ જાયતે શૂરઃ સતેષુ જાયતે શૂરઃ સહસ્રેષુ ચ પંડિતઃ સતેષુ શૂરઃ એકઃ શૂરઃ ભવતિ सहस्रेषु च पंडितः हजार में एक पंडित હોય। तो पंडित कहा यह बंधनम कारयति सह पंडितः, जे बंधन बांधे छे એ पंडित। यह बंधनस्य मुक्तिं प्राप्ति એટલે છેલ્લે જે પિંડનું દાન કરાવે છે એ पंडित। वक्ता सहस्र वक्ता दश सहस्रेषु અને वक्ता 10,000 માં સાહેબ આપના જેવા બંધુ સાહેબ જેવા वक्ता दश सहस्रेषु दाता भवति वाम नवा। दाताओ तो करोड़ों में एक હોય છે એટલે જોરદાર આપણા દિશાના દાતાઓ માટે તાળીઓનો નાદ। ધર્મ કાર્ય માટે તમે જે કર્મ કરો છો, ધર્મ માટે તમે જે કામ કરી રહ્યા છો એ જ મહત્વની વાત છે કે તમે જીવનનો આનંદ લઈ રહ્યા છો। અને સાહેબે જુઓ ને આ બધા જ્યારે ઉદ્બોધન કરી રહ્યા હતા, શુભકામના આપી રહ્યા હતા, ત્યારે મને એમ લાગતું હતું કે સાહેબે કથાકારો દિશામાં ખૂબ તૈયાર કરી નાખ્યા છે। આ બધા કથાકારો તમે એવી વાણી બોલી રહ્યા છો અને એટલું જેટલું મર્યાદિત જેટલું જુએ એટલું બોલી રહ્યા છો એ સાહેબનો પ્રતાપ છે કે જોરદાર ભગવાનભાઈ બંધુ સાહેબ માટે જોરદાર તાળીઓનો નાદ થઈ જાય। અત્ર પ્રકાશભાઈ અસ્તિ પ્રકાશભાઈ રામપ્રસાદ ઠક્કર प्रकाशभाई ज्ञानचंद्रभाई मजेठिया इति द्वय भ्रातौ इदानीं गच्छति। कुत्र गच्छति? उज्जैन्यां गच्छति। किमर्थं गच्छति? अस्माकं एतद् भगवत्कथायाः कृते गौकथायाः कृते तत्र आयोजनं कर्तुं गच्छन्ति। एते द्वौ युवकौ तत्र गत्वा अस्माकं कृते भिन्न व्यवस्थां करिष्यति। प्रकोष्ठ व्यवस्था, स्टार व्यवस्था, स्वच्छता व्यवस्था, भोजन व्यवस्था एतद् सर्वं सेवा कार्यमस्ति। अतः जोरदार एतेषां कृते तालिकानादं भवतु, जोरदार तालिकानादं भवतु। एते अस्माकं विशालनगरस्य सेवकाः सन्ति। शशिकान्तभाई, कमलेशभाई, अन्ये ताराचन्द्रभाई, आनन्दभाई एते सर्वे अपि अस्माकं विशालनगरस्य बान्धवाः समाजसेवकाः सन्ति, गौभक्ताः सन्ति। अस्माकं दिशानगरे एते बहु गौसेवां कुर्वन्ति। अस्माकं भगवान् भाई बन्धु द्वारा एते सर्वे मार्गदर्शनं प्राप्तं कृत्वा समग्र दिशानगरे तो करोति, किन्तु समस्त बनासकांठा जनपदे अपि अस्माकं दिशानगरस्य गौभक्ताः सेवां करोति।
इदानीं शताब्दी महोत्सवस्य कार्यं करोमि समग्र गुजराते भवतः सर्वेषाम् आशीर्वादः मम उपरि अपि अस्ति अतः अहं दिशानगरस्य ये सदस्याः सन्ति तेभ्यः अहं वन्दनं करोमि मम वाणीं विरमामि सर्वेभ्यः मम बहु आशीर्वादः अस्ति अहं तु ब्राह्मणः अस्मि मम समीपे अधिकं तु किमपि नास्ति किन्तु आशीर्वादः अस्ति अतः अहं द्वे हस्तेन आशीर्वादं ददामि भवन्तः सदा सर्वदा धर्मकार्यं कृत्वा अग्रे स्वस्य विकासं कुर्वन्तु इति एव मम आशीर्वादः। जयतु संस्कृत